तृतीयं सम्भाषणम् गृहिण्योः सम्भाषणम् शारदे भवती किं करोति अहो मालती आगच्छतु उपविशतु कुशलीनि किम् आम सर्वं कुशलम् भवती स्वकार्यं करोतु अहं तत्रैव अन्तः मम पाकः न समाप्तः अद्य भोजनार्थं बान्धवाः आगच्छन्ति अतः विशेषपाकः तर्हि आलुकेन क्वथितं करोमि कूष्माण्डेन तेमनं करोमि बहु मरीचिकाः सन्ति खलु मरीचिकया किं करोति लघुमरीचिका कटू महामरीचक्या भर्जम करोमि कयि व्यञ्जनं करोति विन्डि न कहि व्यञ्जनं करोमि उरवारुकेन किं करोमि इति चिन्तयामि उरवारुकं ग्रिञ्जनकं च योजयित्वा कोषं भरिं करोतु भो बहु स्वादिष्टं भवति तथैव करोमि पायसमपि करोमि पर्पटान् अपि भर्जयामि मम पतिः बहु इच्छति अहमपि किञ्चित् साहाय्यं करोमि मास्तु भो भवती उपविशतु मया सह सम्भाषणं करोतु अहं सर्वं करोमि तर्हि अहम सर्वेषां रुचिं पश्यामि सर्वं भवती करोतु